वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एषा अस्ति सप्तदशी कक्ष्या, सप्तदशं सत्रम् अस्ति। अस्मिन् सत्रे अपि केषाञ्चित् प्रयोगाणां विषये परिशीलनं कुर्मः। शुद्धिकौमुदी पुस्तके 65तमं पृष्ठं तत्र अस्ति अन्यतमशब्दविषये चिन्तनं कृतमस्ति पूर्वतने सत्रे। अनन्तरं वाक्यमस्ति अत्र चिकित्सार्थं धनं न स्वीक्रियते। एवं काचित् व्यवस्था अस्ति। चिकित्सां कुर्वन्ति किन्तु शुल्कं न गृह्णन्ति। तस्मिन् अवसरे वाक्यप्रयोगः क्रियते, अत्र उचिता चिकित्सा क्रियते। उचिता चिकित्सा अत्र इति। अत्र उचितशब्दः अस्थाने। उचितशब्दः अस्ति एव संस्कृते, किन्तु अर्थः भिन्नः। अत्र किं वक्तव्यं? चिकित्सा क्रियते किन्तु शुल्कं न स्वीक्रियते। तमेव अर्थं वक्तुं यदि इच्छामः तर्हि उचितशब्दस्य प्रयोगः न करणीयः। अत्र निःशुल्का चिकित्सा क्रियते। निःशुल्का चिकित्सा एवं प्रयोगः करणीयः। उचितशब्दः अस्ति किन्तु अर्थः भिन्नः। उचितशब्दः योग्यः, अर्हः इत्यादीन् अर्थान् बोधयति। ते च अर्थाः अत्र न अपेक्षिताः। शुल्कं विना या चिकित्सा सा भवति निःशुल्का। अस्माकं कार्यकर्तारः अपि वदन्ति, वयं सम्भाषणशिबिरं सञ्चालयामः। तद्विषये वदन्ति, सम्भाषणशिबिरं तु उचितम्। इत्युक्ते उचितं सम्भाषणशिबिरं क्रियते। कस्मिन् अर्थे वदन्तः सन्ति? निःशुल्कम् इत्यर्थे। कश्चन प्रश्नं पृच्छति, सम्भाषणशिबिरस्य निमित्तं कियत् शुल्कं दातव्यम् इति। एषः उत्तरं वदति, शिबिरस्य शुल्कं किमपि नास्ति, उचितं सम्भाषणशिबिरम्, उचितः वर्गः। एतादृशाः प्रयोगाः क्रियमाणाः श्रूयन्ते, किन्तु तादृशः प्रयोगः अयोग्यः भवति। सम्भाषणशिबिरे उचितं शिक्षणं भवति। कः अर्थः? योग्यं शिक्षणं भवति। शुल्कं न स्वीक्रियते इत्यर्थे तथा प्रयोगः दोषाय। अतः सम्भाषणशिबिरे निःशुल्का कक्ष्या भवति। निःशुल्कं, तस्य निःशुल्कशब्दस्य प्रयोगः करणीयः। अनन्तरमस्ति एषः धनिकः उदारी अस्ति। वयं भिन्नभिन्नकार्यक्रमाणां निमित्तं धनसङ्ग्रहार्थं गच्छामः। कुत्र कुत्र गन्तव्यम् इति यदा प्रश्नः भवति, कश्चन कार्यकर्ता वदति, समीपे एव कश्चन धनिकः अस्ति, सः महान् उदारी अस्ति, तस्य समीपं गच्छामः। एतद्वाक्यमस्ति, एषः धनिकः उदारी अस्ति। उदारी इति शब्दः अपशब्दः। किं वक्तव्यं तर्हि? एषः धनिकः उदारः अस्ति। उदारः धनिकः इति प्रयोक्तव्यम्।
उदारः स्वयं धर्मीपरः। औदार्यगुणवान् यः अस्ति सः स्वयं उदारः भवति। अतः उदारः इति शब्दः एव औदार्यगुणसहितं बोधयति। अतः सः धर्मीपरः भवति। औदार्यवान् इत्यर्थः। अतः तस्य धर्मीपरतां गमयितुम् अन्यः मतुबर्थकः प्रत्ययः न आवश्यकः। उदारः इति कथनेनैव तस्मिन् औदार्यम् अस्ति, सः औदार्यसहितः अस्ति इति उक्तम् अभवत्। पुनः तत्र इनि प्रत्ययं योजयित्वा उदारी इति तथा कथनं तु न आवश्यकम्। एषः स्वयम् उदारः। श्रीरामचन्द्रः अत्यन्तम् उदारः आसीत्, तथा कथनं पर्याप्तं। पुनः उदारी इति न वक्तव्यम्। कथ्यते चेत् दोषः भवति। अग्रे अस्ति, यदि सर्वाणि घटकानि सम्यक् कार्यं कुर्वन्ति तर्हि संस्था वर्धते। काचित् संस्था अस्ति, तस्याः संस्थायाः अनेकाः शाखाः सन्ति, बहवः अवयवाः सन्ति। तस्मिन् अर्थे प्रयोगः क्रियते यदि सर्वेपि अवयवाः इत्यर्थे। यदि सर्वाणि अपि घटकानि सम्यक् कार्यं कुर्वन्ति तर्हि संस्था वर्धते। एतादृशः प्रयोगः श्रूयते। अस्माकं संस्थायाः 25 घटकानि सन्ति अस्मिन् राज्ये। तानि सर्वाणि घटकानि यदि सम्यक् कार्यं कुर्वन्ति संस्कृतकार्यं सम्यक् वर्धते इति प्रयोगः श्रूयते। चिन्ता करणीया नास्ति। घटकानि इति प्रयोगः न दोषाय। अतः अत्र प्रयुक्तं सर्वमपि वाक्यं दोषपूर्णमेव इति चिन्तनीयं नास्ति। घटकानि इति प्रयोगः न दोषाय। शब्दान्तरमपि प्रयोक्तुं शक्यम्। यूनिट् इत्यर्थं ज्ञापयितुम् अयं शब्दः प्रयुज्यते। तर्हि घटकम् इति अर्थं, घटशब्दस्य अर्थं वयं जानीमः एव, कुम्भः अस्ति घटः। एवं सति घटकम् इति शब्दः कथमत्र आगतः इति प्रश्नः भवति चेत् सूत्रघटकं पदम् इत्यादयः प्रयोगाः श्रूयन्ते शास्त्रेषु। किमपि एकं सूत्रमस्ति, तत्र कति शब्दाः सन्ति? 5 शब्दाः सन्ति। इदं सूत्रं 5 शब्दघटितं सूत्रम् अस्ति। सूत्रस्य घटकानि सन्ति एतानि पदानि। एवं प्रयोगः शास्त्रेषु अपि श्रूयते। अत्र घटकपदस्य सम्बन्धकल्पनम् अङ्गम् इत्यादयः अर्थाः। तस्मात् घटकपदं परम्परया यूनिट् इति अर्थं बोधयितुम् अर्हति। वयं यदा वदामः अस्माकं संस्थायाः 25 घटकानि सन्ति इति वदामश्चेदपि सः घटकशब्दः अङ्गम् इति अर्थं बोधयितुं शक्नोति। अतः तस्मात् कारणात् वयम् अस्माकं संस्कृतभारत्याः 30 घटकानि सन्ति इत्यादि प्रयोगान् कुर्मः चेत् न दोषाय। यदि एतेन पदेन न तुष्टिः तर्हि पदान्तरं प्रयुज्यतां नाम। एतस्य पदस्य प्रयोगेण मम तृप्तिः न भवति,
इति यदि कश्चित् चिन्तयते तर्हि अन्यं शब्दम् अन्यत् पदं स्वीकरोतु नाम सः। अग्रिमं वाक्यमस्ति, किञ्चित् जागरूकतया श्रोतव्यम्। बहूनां विप्रतिपत्तिः भवितुम् अर्हति एव। शुद्धिकौमुदी पुस्तके 66तमं पृष्ठं प्रथमं वाक्यमस्ति, एतस्य पुस्तकस्य मुद्रणाय उत्तमस्य कर्गजस्य उपयोगः कृतः। कर्गजस्य उपयोगः कृतः अस्ति। कर्गजः इत्येतस्य परिहारः वरं कागदस्य इति प्रयोगः उचितः। ज्ञायते मया देशे अनेकेषु राज्येषु कर्गजम् इति शब्दस्य प्रयोगः क्रियमाणः अस्ति, किन्तु ग्रन्थकारः अभिप्रैति तस्य शब्दस्य प्रयोगस्य परिहारः वरं न करणीयः इति न वदति सः, तस्य परिहारः वरं। तर्हि कस्य शब्दस्य प्रयोगः करणीयः? कागदम् इति शब्दः अस्ति, कागदशब्दस्य प्रयोगः उचितः। किमर्थम् इति चेत् कर्गजशब्दस्य प्रयोगः बहुत्र क्रियमाणः दृश्यते, किन्तु तस्य व्युत्पत्तिः का इति न ज्ञायते। कस्मिन्नपि कोशे कर्गजशब्दस्य व्युत्पत्तिः दर्शिता नास्ति। अस्माकं दृष्टिपथं तु न आगता। तस्मात् कारणात् किं वक्तव्यम् इति चेत् पेपर् इत्यर्थः बोधयितुम् इष्टः। तस्मिन् अर्थे कागदशब्दस्य प्रयोगः वरम्। स च शब्दः प्रयुक्तपूर्वः। कागदम् इति यः शब्दः अस्ति तस्य शब्दस्य प्रयोगः पूर्वमपि कृतः अस्ति। प्रकृतिप्रत्ययादि विवेकयुक्तः च। अत्र का प्रकृतिः कः प्रत्ययः इति विवेचनमपि कृतं दृश्यते। कागः नाम कागवर्णः मस्यादिः, मसि इंक् शायि इति वदामः, मस्यादिः दीयते अत्र। कश्चन किमपि लिखति इत्युक्ते किं करोति सः? लेखन्या मशीन् ततः स्वीकृत्य अत्र निदधाति। तस्मात् कारणात् एव कागः नाम कागवर्णः मस्यादिः दीयते अत्र इति विग्रहः। तस्मात् कारणात् कागदम् इति सिद्धम् अभवत्। प्राचीनः प्रयोगः अपि दृश्यते। प्रयोगः यथा भूर्जे वा वसने रक्ते क्षौमे वा तालपत्रके कागदे वाष्टगन्धेन इति इत्यादि मन्त्रकल्पद्रुम नामके ग्रन्थे प्रयोगः कृतः दृश्यते। तस्मात् कारणात् प्राचीनः प्रयोगः शिष्टः प्रयोगः दृश्यते। एतस्मात् कारणात् वयं कागदशब्दस्य प्रयोगं कर्तुं शक्नुमः। कर्गजशब्दस्य प्रयोगः कृतः चेत् व्युत्पत्तिप्रदर्शनं न शक्यम्। कश्चन यदि पृच्छति कर्गजशब्दस्य का व्युत्पत्तिः, वयं वक्तुं न शक्नुमः। कागदशब्दस्य प्रयोगं कुर्मः चेत् भवतां मातृभाषायां यथा कन्नडभाषायां कागदशब्दः अस्ति एव, तमेव शब्दं स्वीकृतवान् खलु इति कश्चन पृच्छति चेत् न, अयं शब्दः संस्कृतशब्दः, व्युत्पत्तिरपि दर्शयितुं शक्यते इति। कागः नाम कागवर्णः मस्यादिः दीयते अत्र इति कागदम् इति अहं व्युत्पत्तिमपि दर्शयितुं शक्नोमि। तस्मात् कारणात्
कागदशब्दस्य प्रयोगः एव वरम्। अग्रिमं वाक्यमस्ति। कश्चन वर्गः आयोजितः अस्ति, वर्गनिमित्तं बहवः आगताः सन्ति, तान् उद्दिश्य वयं वदन्तः स्मः, अत्र सर्वाणि सौविध्यानि सन्ति, बहिः न गन्तव्यं, सर्वैः अत्रैव स्थातव्यं। किमर्थम् इति चेत् अत्र सर्वाणि सौविध्यानि सन्ति। अत्र आनुकूल्यानि इति शब्दः शब्दान्तरं वा प्रयोक्तव्यम्। सौविध्यं सौविध्यानि इति प्रयोगः न करणीयः इति वदन्नस्ति ग्रन्थकारः। किमर्थम् इति चेत् सौविध्यशब्दं प्रथमं चिन्तयामः। शोभना, विधा, सुविधा, ततः स्वार्थे ह्यञ् प्रत्यये कृते सति सौविध्यम् इति रूपस्य सिद्धिः भवति। तर्हि विधा नाम का इति चेत् विधा नाम प्रकारः। अत्र प्रकारार्थस्य न कोऽपि सम्बन्धः। सर्वं सौविध्यमस्ति इति उच्यते किल, सर्वे प्रकाराः सन्ति इति कथयितुं न इष्टम्। अतः प्रकारार्थस्य न कोऽपि सम्बन्धः। अतः अस्थाने एतस्य शब्दस्य प्रयोगः। आनुकूल्यम् इति प्रयोगः, सौलभ्यम् इति प्रयोगः वा अत्र औचित्यम् आवहति। किं वक्तव्यं? बहिः न गन्तव्यं। किमर्थमिति चेत् अत्र सर्वाणि आनुकूल्यानि सन्ति, अथवा सर्वाणि सौलभ्यानि सन्ति इति प्रयोगः वरम् इति ग्रन्थकारस्य आशयः। अथवा शिष्टप्रयोगः यदि कोऽपि स्यात्, शिष्टप्रयोगः यदि कोऽपि स्यात् तर्हि इत्थं तस्य समर्थनं शक्यम्। सुकरतया विधत्ते इति सुविधः। प्रथमं सुविधशब्दः सम्पाद्यते। सुकरतया विधत्ते इति सुविधः। आतश्च उपसर्गे इति कः कप्रत्ययः। सुविधस्य भावः सौविध्यम्। प्रथमं सुविधशब्दं सम्पाद्य अनन्तरं सुविधस्य भावः सौविध्यम् इति कष्टेन साधनीयं भवति। स्थितस्य गतिः दर्शिता, अत्र स्थितस्य गतिः दर्शिता अस्ति। पूर्वमपि उक्तमासीत् स्थितस्य गतिः चिन्तनीया इति। प्रयोगः स्थितः अस्ति, काचित् गतिः दर्शनीया, तस्मात् कारणात् स्थितस्य गतिः दर्शिता अत्र। तथापि आनुकूल्यशब्दस्य प्रयोगः एव वरम् इत्यत्रैव नैर्भर्यम् अस्माकम्। अस्माकं नाम ग्रन्थकारस्य हेगडे महोदयस्य एषः आशयः अस्ति। मम अस्य अन्यदपि किञ्चित् चिन्तनमस्ति। यद्यपि सौविध्यशब्दः न, तस्मिन्नेव अर्थे संविधा इति शब्दस्य प्रयोगः अस्ति। कालिदासकवेः रघुवंशमहाकाव्ये प्रथमसर्गे एव एतस्य शब्दस्य प्रयोगः अस्ति। दिलीपः सपत्नीकः यदा वसिष्ठस्य आश्रमं गच्छति, तस्य निवासार्थं वसिष्ठः व्यवस्थां कल्पयति। तदवसरे कालिदासः एवं लिखति, सत्यामपि तपःसिद्धौ नियमापेक्षया मुनिः कल्पवित् कल्पयामास
वन्यामेवास्य संविधाम्। वसिष्ठः दिलीपस्य निमित्तं वन्यामेव संविधां कल्पितवान्। कः अर्थः? संविधा नाम सौलभ्यम् इत्येव, आनुकूल्यम् इत्येव। महाराजस्य निमित्तमपि सः वन्यामेव संविधां कल्पितवान्। अतः अत्र सौविध्यम् अथवा सौलभ्यम् इत्यर्थे संविधा शब्दस्य प्रयोगः अस्ति। मल्लिनाथः स्वव्याख्याने तद्विषये लिखति संविधीयते अनया इति संविधा। संविधा शब्दस्य व्युत्पत्तिः दर्शिता अस्ति। तर्हि सुष्ठु विधीयते अनया इति सुविधा भवितुमर्हति। तथा कल्पितं चेत् अनन्तरं शनि प्रत्ययं कृत्वा सौविध्यम् इति साधयितुं शक्नुमः। अतः सौविध्यम् अत्र सौविध्यानि इति अपि प्रयोगः भवितुमर्हति इति अस्य जनस्य आशयः। किन्तु ग्रन्थकारस्य आशयस्तु अस्ति अत्र आनुकूल्यशब्दस्य प्रयोगः एव वरम् इति वदति सः। भवतु नाम अग्रे पश्यामः। अनन्तरं वाक्यमस्ति ग्रामान्तरप्रदेशे मम गृहम् अस्ति। कस्मिन् अर्थे एतस्य वाक्यस्य प्रयोगः क्रियते इति चेत् महत् बेङ्गळूरु नगरम् अस्ति। नगरं परितः बहिः केचन ग्रामाः सन्ति, शताधिकाः ग्रामाः सन्ति। सः जनः महानगरे न निवसति। नगरात् महानगरात् बहिः कुत्रापि ग्रामे निवसति। सः वदन् अस्ति मम गृहं महानगरे नास्ति, ग्रामान्तरप्रदेशे मम गृहमस्ति। एतादृशवाक्यप्रयोगः श्रूयते। ग्रामान्तरप्रदेशे इति प्रयोगः अयुक्तः। ग्रामप्रदेशे इति अमुक ग्रामजनपदे कस्यचित् नगरस्य नाम वक्तव्यम्। आनेकल् इति बेङ्गळूरु समीपे अस्ति। आनेकल् ग्रामजनपदे एवं किमपि वक्तव्यं भवति। किमर्थम् इति चेत् ग्रामान्तरशब्दः अस्ति संस्कृते। अन्यः ग्रामः ग्रामान्तरं, ग्रामान्तरं भवति अन्यः ग्रामः। अन्यस्मिन् ग्रामे वसामि इत्यर्थः अत्र न विवक्षितः। किं वक्तुमिच्छति सः इति चेत् केषाञ्चित् महानगराणां नाम्ना एव जनपदाः नाम जिल्लापदवाच्याः अपि भवन्ति। तादृशे वसन् कश्चित् उपर्युक्तं वचनं वदति। अतः अत्र ग्रामान्तरशब्दः परिहरणीयः। तत्र जिल्लाक्षेत्रं सूचयितुं समुचितं पदान्तरं प्रयोक्तव्यम्। सरलम् उदाहरणान्तरं वदामि, इतोपि स्पष्टं भवेत्। संस्कृतभारत्याः बेङ्गळूरु महानगरस्य एका शाखा अस्ति। ग्रामप्रदेशाः सन्ति तत्र। तर्हि बेङ्गळूरु ग्रामान्तरेपि एका शाखा अस्ति। एवं प्रयोगः क्रियते। जनपदद्वयं, बेङ्गळूरु नगरम् इति एकः जनपदः, बेङ्गळूरु ग्रामान्तरम् इति अन्यः जनपदः। एवं प्रयोगः क्रियते। किन्तु तथा प्रयोगः न करणीयः। बेङ्गळूरु महानगरम् इति एकः जनपदः। तर्हि किं वक्तव्यं? बेङ्गळूरु ग्रामप्रदेशः, तथा किमपि शब्दान्तरं चिन्तनीयम्। बेङ्गळूरु ग्रामान्तरम् इत्येव कश्चन जनपदः, तथा प्रयोगः न करणीयः एतस्य शब्दस्य विषये। तद् जिल्लाक्षेत्रं सूचयितुं
समुचितं पदान्तरं प्रयोक्तव्यम्। बेङ्गळूरुग्रामजनपदः इत्यपि वक्तुं शक्नुयाम कदाचित्। बेङ्गळूरुमहानगरजनपदः, बेङ्गळूरुग्रामजनपदः इत्यपि वक्तुं शक्येत। किञ्चित् चिन्तनं करणीयम्। एवं तु बेङ्गळूरुमहानगरजनपदः, बेङ्गळूरुग्रामान्तरजनपदः एवं प्रयोगः न करणीयः इति तात्पर्यम्। अग्रिमं वाक्यमस्ति, येन सम्मानम् अवमानञ्च समानतया दृश्यते सः समदर्शी। समदर्शी कश्चन अस्ति, स्थितप्रज्ञः कश्चन अस्ति। सः किं करोति इति चेत् सर्वमपि समानतया पश्यति। तस्य विषये वाक्यम् उच्यते, येन सम्मानम् अवमानञ्च समानतया दृश्यते सः समदर्शी। दोषपूर्णं वाक्यमस्ति। सम्मानः अवमानः च समानतया येन दृश्यते सः समदर्शी। पुल्लिङ्गशब्दस्य प्रयोगः करणीयः। सम्मानः अवमानः च। किमर्थम् इति चेत् सम्मान अवमान शब्दौ पुल्लिङ्गौ एव, पुल्लिङ्गशब्दौ एव स्तः। गर्वोऽभिमानोऽहङ्कारः इति अमरकोशः अत्र प्रमाणम्। गर्वः, अभिमानः, अहङ्कारः त्रयः अपि पुल्लिङ्गाः शब्दाः सन्ति। सम्मान अवमानयोः, एकः शब्दः सम्मानशब्दः,